यद्गोपीवदनेन्दुमण्डनमभूत् कस्तूरिकापत्रकम् यल्लक्ष्मीकुच सातकुम्भकलशे व्याकोशमिन्दीवरम् यन्निर्वाणविधानसाधनविदो सिद्धाञ्जनं योगिनां तन्नः श्यामलम् आविरस्तु हृदये कृष्णाभिधानं महः राधा मनोरम रमावर रासलीला गानामृतैकपणितिं कविराजराजं श्रीमाधवार्चनविदौ अनुराग सत्म पद्मावती प्रियतमं प्रणतोऽस्मि नित्यम् श्री गोपाल विलासिनी वलय सत्रत्नादि मुक्ता श्रीराधापति पादपद्म भजन आनंदादिमग्नो निशं लोके सत्कविराजराज इति यः ख्यातो दयाम्बोनिधिः तं वंदे जयदेव सद्गुरुमहं पद्मावती वल्लभं पद्मावती वल्लभं मेघैर्मेदुरम् अम्बरं वनभुवः श्यामहादमालद्रुमैः नक्तं पीरुरयं त्वमेव दधिमं राधे गृहं प्रापय इत्थं नन्दनिषेधनिदेशतः चलितयोः प्रत्यत्वकुञ्जद्रुमम् जयन्ती यमुना कूलेरः केळयः वाग्देवता चरितचित्तितचित्त सद्मा पद्मावती चरणचारणचक्रवर्ती श्रीवासुदेवरति केळि कदा समेतं येतं करोति जयदेवः कविप्रपन्नम् यदि हरिस्मरणे सरसं मनः यदि विलासकलासुकुदूकलं मधुरकोमलकान्तपदावलिं शृणुतता जयदेव सरस्वती जयदेव सरस्वती वाचः पल्लवयत्युमापतिधर सन्दर्पसूत्रं जानीते जयदेव एव चरणः श्लाघ्यो दुरुहतृते शृङ्गारोद्धरः सत्प्रमेयरसनैः आचार्यो गोवर्धनः स्पर्तिकोऽपि न विश्रुतः श्रुतिधरोदो कविष्मापतिः कविष्मापतिः